श्री गायत्री रामायणम् तपस्वाध्याय निरतम् तपस्वी वाग्विदाम्बरम् नारदम् परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम् सहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दनः ऋषिभिः पूजितः सम्यक् यथेन्द्रो विजयी पुरा विश्वामित्रः स धर्मात्मा श्रुत्वा जनकभाषितम् वत्स रामधनुः पश्य इति राघवमब्रवीत् तुष्टावास्य तदा वंशम् प्रविश्य स विशाम्पतेः शयनीयम् नरेन्द्रस्य तदासाद्य व्यतिष्ठत वनवासं हि संख्याय वासांस्याभरणानि च भर्तारमनुगच्छन्त्यै सीतायै श्वशुरो ददौ राजा सत्यम् च धर्मश्च राजा कुलवतां कुलम् राजा माता पिता चैव राजा हितकरो नृणाम् निरीक्ष्य स मुहूर्तम् तु ददर्श भरतो गुरुम् उटजे राममासीनम् जटावल्कलधारिणम् यदि बुद्धिः कृता द्रष्टुम् अगस्त्यम् तम् महामुनिम् अद्यैव गमने बुद्धिम् रोचयस्व महायशः भरतस्यार्यपुत्रस्य श्वश्रूणाम् मम च प्रभो मृगरूपमिदम् व्यक्तम् विस्मयम् जनयिष्यति गच्छ शीघ्रमितो राम सुग्रीवम् तम् महाबलम् वयस्यम् तम् कुरु क्षिप्रम् इतो गत्वाद्य राघव देशकालौ प्रतीक्षस्व क्षममाणः प्रिया प्रिये सुखदुःखसहः काले सुग्रीववशगो भव वन्द्यास्ते तु तपःसिद्धाः तपसा वीतकल्मषाः प्रष्टव्यास्तेऽपि सीतायाः प्रवृत्तिम् विनयान्वितैः स निर्जित्य पुरीम् श्रेष्ठाम् लङ्काम् ताम् कामरूपिणीम् विक्रमेण महातेजा हनुमान् मारुतात्मजः धन्या देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः मम पश्यन्ति ये नाथम् रामम् राजीवलोचनम् मङ्गलाभिमुखी तस्य सा तदासीन् महाकपेः उपतस्थे विशालाक्षी प्रयता हव्यवाहनम् हितम् महार्थम् मृदुहेतुसंहितम् व्यतीतकालायति सम्प्रतिक्षमम् निशम्य तद्वाक्यमुपस्थितज्वरः प्रसङ्गवान्नुत्तरमेतदब्रवीत् धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्तोऽयम् विभीषणः लङ्कैश्वर्यम् ध्रुवम् श्रीमान् अयम् प्राप्नोत्यकण्टकम् यो वज्रपाताशनिसन्निपातात् न चुक्षुभेनापि चचाल राजा स रामबाणाभिहतो भृशार्तः चचाल चापम् च मुमोच वीरः यस्य विक्रममासाद्य राक्षसा निधनम् गताः तम् मन्ये राघवम् वीरम् नारायणमनामयम् न ते ददृशिरे रामम् दहन्तमरिवाहिनीम् मोहिताः परमास्त्रेण गान्धर्वेण महात्मना प्रणम्य देवताभ्यश्च ब्राह्मणेभ्यश्च मैथिली
बद्धाञ्जलिपुटा चेदम् उवाचाग्निसमीपतः चलनात् पर्वतेन्द्रस्य गणादेवाश्च कम्पिताः चचाल पार्वती चापि तदाश्लिष्टा महेश्वरम् दाराः पुत्राः पुरं राष्ट्रम् भोगाच्छादनभाजनम् सर्वमेवाविभक्तन्नो भविष्यति हरीश्वरः यामेव रात्रिं शत्रुघ्नः पर्णशालां समाविशत तामेव रात्रिं सीतापि प्रसूता दारकद्वयम् इदं रामायणं कृत्स्नम् गायत्री बीजसंयुतम् त्रिसन्ध्यं यः पठेन्नित्यम् सर्वपापैः प्रमुच्यते यावदावर्तते चक्रम् यावती च वसुन्धरा तावत् वर्षसहस्राणि स्वामित्वम् अवधारय।